श्री परमेश्वर स्तुतिः वसिष्ठ कृतम् लिङ्गमूर्तिम् शिवम् स्तुत्वा गायत्र्या योगमाप्तवान् निर्वाणम् ब्रह्म वसिष्ठोऽन्यश्च शङ्करात् नमः कनकलिङ्गाय वेदलिङ्गाय वै नमः नमः व्योमलिङ्गाय वै नमः नमः सहस्रलिङ्गाय वह्निलिङ्गाय वै नमः नमः पुराणलिङ्गाय श्रुतिलिङ्गाय वै नमः नमः पातालिङ्गाय ब्रह्मलिङ्गाय वै नमः नमो रहस्यलिङ्गाय सप्तद्वीपोर्ध्वलिङ्गिने नमः सर्वात्मलिङ्गाय सर्वलोकाङ्गलिङ्गिने समस्तव्यक्तलिङ्गाय बुद्धिलिङ्गाय वै नमः नमो नमोऽहङ्कारलिङ्गाय भूतलिङ्गाय वै नमः नम इन्द्रियालिङ्गाय नमस्तन्मात्रलिङ्गिने नमः पुरुषलिङ्गाय भावलिङ्गाय वै नमः नमो रजोर्ध्वलिङ्गाय सत्त्वलिङ्गाय वै नमः नमस्ते भवलिङ्गाय नमस्त्रैगुण्यलिङ्गिने नमोऽनागतलिङ्गाय तेजोलिङ्गाय वै नमः नमो वायुर्ध्वलिङ्गाय श्रुतिलिङ्गाय वै नमः नमस्ते अथर्वलिङ्गाय सामलिङ्गाय वै नमः नमो यज्ञाङ्गलिङ्गाय यज्ञलिङ्गाय वै नमः नमस्ते तत्त्वलिङ्गाय देवानुगतलिङ्गिने दिशनः परमं योगम् अपत्यं मत्समं तथा ब्रह्म चैवाक्षयं देव क्षमम् चैव परम् विभो अक्षयत्वम् च वंशस्य धर्मे च मतिमक्षयाम् अग्निरुवाच वसिष्ठेन स्तुतः शम्भुस्तुष्ठः श्रीपर्वते पुरा वसिष्ठाय वरम् दत्त्वा तत्रैवान्तरधीयत इत्याग्ने महापुराणे सप्तदशाधिकद्विशततमोऽध्याये वसिष्ठकृत परमेश्वरस्तुतिः